श्रीवनदुर्गायै नमः आवाहयामि आसनम् भद्रकाळि नमस्तेऽस्तु भक्तानामीप्सितार्थदे स्वर्णसिंहासनं चारु प्रीत्यर्थं प्रतिगृह्यताम् ॐ श्रीवनदुर्गायै नमः आसनं समर्पयामि पाद्यम् सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते कृताञ्जलिपुटो भक्त्या स्वागतं कल्पयाम्यहम् ॐ श्रीवनदुर्गायै नमः पादारविन्दयोः पाद्यं समर्पयामि अर्घ्यम् महालक्ष्मी महामाये महाविद्यास्वरूपिणी अर्घ्यमापाच्याचमनं देवि गृहाण परमेश्वरी ॐ श्रीवनदुर्गायै नमः हस्तयोः अर्घ्यं समर्पयामि मधुपर्कः आचमनीयम् ॐ दूर्वाङ्कुरसमायुक्तं गन्धादिसुमनोहरम् आचमनीयं मया दत्तन्नारायणे नमोऽस्तु ते ॐ श्रीवनदुर्गायै नमः मुखे शुद्ध आचमनीयं समर्पयामि मधुपर्कः ॐ दूर्वाङ्कुरसमायुक्तं गन्धादिसुमनोहरम् मधुपर्कं मया दत्तन्नारायणे नमोऽस्तु ते ॐ मधुपातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुरक्तमुदोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ श्रीवनदुर्गायै नमः मधुपर्कं समर्पयामि मधुपर्कप्राशनानन्तरं शुद्ध आचमनीयं समर्पयामि स्नानं शुद्धोदकसमायुक्तं गङ्गासलिलमुत्तमं स्नानं गृहाण देवेशि भद्रकाळि नमोऽस्तु ते ॐ आपोहिष्ठामयो भुवस्थान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः ॐ श्रीवनदुर्गायै नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रं गृहाण देवेशि देवाङ्गसदृशं नवम् विश्वेश्वरि महामाये नारायणि नमोऽस्तु ते ॐ अभिवस्त्रा सुवसनान्यर्षाभिधेनुः सुदुःखाः पूयमानः अभिचन्द्राभर्ता वेनो हिरण्याभ्यश्वान् रथिनो देवसोमा युवं वस्त्राणि पीबसा वासाथे युवोरच्छिद्रामन्तावोह सर्गाः अवातिरतमनृतानि विश्वाऋतेनामित्रावरुणा सचेथे ॐ श्रीवनदुर्गायै नमः वस्त्रं समर्पयामि उपवीतम् क्षकान्तकर्कोटनागयज्ञोपवीतिने सौवर्णं यज्ञसूत्रं ते ददामि हरिसेविते ॐ श्रीवनदुर्गायै नमः उपवीतं समर्पयामि आभरणम् नानारत्नविचित्राढ्यान् वलयान् सुमनोहरान् अलङ्कारान् गृहाणत्वं ममाभीष्टप्रदा भव ॐ श्रीवनदुर्गायै नमः आभरणं समर्पयामि सुमङ्गलीरियं वधूरिमां समेत पश्यात सौभाग्यमस्यै दत्त्वा याथास्तं विपरेतना ॐ श्रीवनदुर्गायै नमः आभरणं समर्पयामि गन्धं चन्दनसंयुक्तं कुङ्कुमादिविमिश्रितं गृह्णीष्व देवि लोकेशि जगन्मातर्नमोऽस्तु ते गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् ॐ गन्धं चन्दनसंयुक्तं कुङ्कुमादिविमिश्रितं गृह्णीष्व देवि लोकेशि जगन्मातर्नमोऽस्तु ते बिल्ववृक्षकृतावासे बिल्वपत्रप्रिये शुभे बिल्ववृक्षसमुद्भूतो गन्धश्च प्रतिगृह्यताम् ॐ गोदावरि नमस्तुभ्यं सर्वाभीष्टप्रदायिनी सर्वलक्षणसम्भूते दुर्गे देवी नमोऽस्तु ते ॐ श्रीवनदुर्गायै नमः हरिद्राखण्डमालां समर्पयामि
ఆభరణం నానారత్నవిచిత్రాఢ్యాన్ వలయాన్ సుమనోహరాన్ అలంకారాన్ గృహాణ త్వం మమాభీష్టప్రదా భవ. ఓం శ్రీవనదుర్గాయై నమః. ఆభరణాని సమర్పయామి. అక్షతాః. ఓం అక్షతాన్ శుభదాన్ దేవి హరిద్రాచూర్ణమిశ్రితాన్ प्रतिगृह्णीष्व कौमारि दुर्गा देवी नमोऽस्तुते. ఓం శ్రీవనదుర్గాయై నమః. అక్షతాన్ సమర్పయామి. పుష్పాణి मालती बिल्व मंदार कुन्द जाति विमिश्रितम् पुष्पं गृहाण देवेशि सर्वमङ्गलदा भव. शिवपत्नि शिवे देवि शिवभक्त भयापहे द्रोण पुष्पं मया दत्तं गृहाण शिवदा भव. ఓం శ్రీవనదుర్గాయై నమః. పుష్పాణి సమర్పయామి. అథ సహస్రనామార్చనం కరిష్యే. ఓం శివాయై నమః. ఓం ఉమాయై నమః. ఓం రమాయై నమః. ఓం శక్త్యై నమః. ఓం అనంతాయై నమః. ఓం నిష్కలాయై నమః. ఓం అమలాయై నమః. ఓం శాంతాయై నమః. ఓం మాహేశ్వర్యై నమః. ఓం నిత్యాయై నమః. ఓం శాశ్వతాయై నమః. ఓం పరమాయై నమః. ఓం క్షమాయై నమః. ఓం అచింత్యాయై నమః. ఓం కేవలాయై నమః. ఓం అనంతాయై నమః. ఓం శివాత్మనే నమః. ఓం పరమాత్మికాయై నమః. ఓం అనాదయే నమః. వ్యయాయై నమః. ఓం శుద్ధాయై నమః. సర్వజ్ఞాయై నమః. ఓం సర్వగాయై నమః. సదాయై నమః. ఓం ఏకానేక విభాగస్థాయై నమః. ఓం మాయాతీతాయై నమః. ఓం సునిర్మలాయై నమః. మహామాహేశ్వర్యై నమః. ఓం సత్యాయై నమః. ఓం మహాదేవ్యై నమః. ఓం నిరంజనాయై నమః. ఓం కాష్ఠాయై నమః. ఓం సర్వాంతరస్థాయై నమః. ఓం శక్త్యై నమః. ఓం అత్రిలాలితాయై నమః. ఓం సర్వాయై నమః. ఓం సర్వాత్మికాయై నమః. ఓం విశ్వాయై నమః. ఓం జ్యోతిరూపాయై నమః. ఓం అక్షరాయై నమః. ఓం అమృతాయై నమః. ఓం శాంతాయై నమః. ఓం ప్రతిష్ఠాయై నమః. ఓం సర్వేషాయై నమః. ఓం నివృత్తయే నమః. ఓం అమృతప్రదాయై నమః. ఓం వ్యోమమూర్తయే నమః. ఓం వ్యోమసంస్థాయై నమః. ఓం వ్యోమాధారాయై నమః. ఓం అచ్యుతాయై నమః. ఓం అతులాయై నమః. ఓం అనాదినిధనాయై నమః. ఓం అమోఘాయై నమః. ఓం కారణాత్మకమలాకులాయై నమః. ఓం ఋతుప్రథమజాయై నమః. ఓం అనాభయే నమః. ఓం అమృతాత్మసమాశ్రయాయై నమః. ఓం ప్రాణేశ్వర ప్రియాయై నమః. ఓం రమ్యాయై నమః. ఓం మహామహిషఘాతిన్యై నమః. ఓం ప్రాణేశ్వర్యై నమః. ఓం ప్రాణరూపాయై నమః. ఓం ప్రధానపురుషేశ్వర్యై నమః. ఓం సర్వశక్తికలాయై నమః. ఓం అకామాయై నమః. ఓం महिषेष्ट विनाशिन्यै नमः। ओम सर्वकार्यनियन्त्र्यै नमः। ओम सर्वभूतेश्वरेश्वर्यै नमः। ओम अंगदादिधरायै नमः। मुकुटधारिण्यै नमः। ओम सनातन्यै नमः। ओम महानन्दायै नमः। ओम आकाशयोनये नमः। ओम चित्प्रकाशस्वरूपायै नमः। ओम महायोगेश्वरेश्वर्यै नमः। ओम महामायायै नमः। ओम सुदुष्पारायै नमः। ओम मूलप्रकृत्यै नमः। ओम ईशिकायै नमः। ओम संसारयोनये नमः। ओम सकलायै नमः। ओम सर्वशक्तिसमुद्भवायै नमः। ओम संसारपारायै ओम नमः। दुर्वारायै नमः। ओम दुर्निरीक्षायै ओम नमः। दुरासदायै नमः। ओम प्राणशक्त्यै ओम नमः। सेव्यायै नमः। ओम योगिन्यै ओम नमः। परमायै कलायै नमः। ओम महाविभूत्यै ओम नमः। दुर्दर्शायै नमः। ओम मूलप्रकृतिसम्भवायै ओम नमः। आद्यनन्तविभवायै नमः। ओम परार्थायै नमः। ओम पुरुषारणये नमः। ओम सर्गस्थित्यन्तकृते नमः। दुर्वाच्यायै नमः। ओम दुरत्ययायै नमः। ओम शब्दगम्यायै नमः। ओम शब्दमायायै नमः। ओम शब्दाख्यानन्दविग्रहायै नमः। ओम प्रधानपुरुषातीतायै नमः। ओम प्रधानपुरुषात्मिकायै नमः। ओम पुराण्यै नमः। ओम जन्मयायै नमः। ओम पुंसामिष्टदायै नमः। ओम पुष्टिरूपिण्यै नमः। ओम भूतान्तरस्थायै नमः। ओम गूढस्थायै नमः। ओम महापुरुषसंज्ञितायै नमः। ओम जन्ममृत्युजरातीतायै नमः। ओम सर्वशक्तिस्वरूपिण्यै नमः। ओम वाञ्छाप्रदायै नमः। ओम अनवच्छिन्नप्रधानानुप्रवेशिन्यै नमः। ओम क्षेत्रज्ञायै नमः। ओम अचिन्त्यशक्त्यै नमः। ओम अव्यक्तलक्षणायै नमः। ओम मलापवर्जितायै नमः। ओम अनादिमायायै नमः। ओम तृतयतत्त्विकायै नमः। ओम प्रीत्यै नमः। ओम प्रकृत्यै नमः। ओम महावासायै नमः। ओम महामायायै नमः। ओम नगोत्पन्नायै नमः। ओम तामस्यै नमः। ओम ध्रुवायै नमः। व्यक्ताव्यक्तात्मिकायै नमः। ओम कृष्णायै नमः। ओम रक्तायै नमः। ओम शुक्लायै नमः। ओम अकारणायै नमः। ओम कार्यजनन्यै नमः। ओम नित्यप्रसवधर्मिण्यै नमः। ओम सर्गप्रलयमुक्तायै नमः। ओम सृष्टिस्थित्यन्तधर्मिण्यै नमः। ओम ब्रह्मगर्भायै नमः। चतुर्विंशस्वरूपायै नमः। ओम पद्मवासिन्यै नमः। ओम अच्युताह्लादिकायै नमः। ओम विद्युते नमः। ब्रह्मयोन्यै नमः। ओम महालयायै नमः। ओम महालक्ष्म्यै नमः। ओम समुद्भावभावितात्मने नमः। ओम महेश्वर्यै नमः। ओम महाविमानमध्यस्थायै नमः। ओम महानिद्रायै नमः। ओम सकौतुकायै नमः। ओम सर्वार्थधारिण्यै नमः। ओम सूक्ष्मायै नमः। ओम अविद्धायै नमः। ओम परमार्थदायै नमः। अनन्तरूपायै ओम नमः। अनन्तार्थायै नमः। ओम पुरुषमोहिन्यै नमः। ओम अनेकानेकहस्तायै नमः। ओम
कालत्रय विवर्जितायै नमः ब्रह्मजन्मने नमः हरप्रीतायै नमः मत्यै नमः ब्रह्मशिवात्मिकायै नमः ब्रह्मेश विष्णु संपूज्यायै नमः ब्रह्माख्यायै नमः ब्रह्मसंहितायै नमः व्यक्तायै नमः प्रथमजायै नमः ब्राह्म्यै नमः महारात्र्यै नमः ज्ञानस्वरूपायै नमः वैराग्यरूपायै नमः ऐश्वर्यरूपिण्यै नमः धर्मात्मिकायै नमः ब्रह्ममूर्त्यै नमः ओम प्रतिश्रुतपुमर्थकायै नमः अपायोनये नमः स्वयंभूतायै नमः मानस्यै नमः तत्त्वसम्भवायै नमः ईश्वरप्रियायै नमः शङ्करार्धशरीरिण्यै नमः भवान्यै नमः रुद्राण्यै नमः महालक्ष्म्यै नमः अम्बिकायै नमः महेश्वरसमुत्पन्नायै नमः मुक्तिमुक्तिप्रदायिन्यै नमः सर्वेश्वर्यै नमः सर्ववन्द्यायै नमः नित्यमुक्तायै नमः सुमानसायै नमः महेन्द्रोपेन्द्रनमितायै नमः शाङ्कर्यै नमः ईशानुवर्तिन्यै नमः ईश्वराराध्यसनकतायै नमः महेश्वरपतिव्रतायै नमः संसारशोषिण्यै नमः पार्वत्यै नमः हिमवत्सुतायै नमः परमानन्ददात्र्यै नमः गुणाग्रायै नमः योगदायै नमः ज्ञानमूर्त्यै नमः सावित्र्यै नमः लक्ष्म्यै नमः श्रियै नमः कमलायै नमः अनन्तगुणगम्भीरायै नमः पुरोनीलमणिप्रभायै नमः सरोजनिलयायै नमः गङ्गायै नमः योगिध्येयायै नमः सुरार्धिन्यै नमः सरस्वत्यै नमः सर्वविद्यायै नमः जगज्येष्ठायै नमः सुमङ्गलायै नमः वाग्देव्यै नमः वरदायै नमः वर्यायै नमः कीर्त्यै नमः सर्वार्थसाधिकायै नमः वागीश्वर्यै नमः ब्रह्मविद्यायै नमः महाविद्यायै नमः सुशोभनायै नमः ग्राहविद्यायै नमः वेदविद्यायै नमः धर्मविद्यायै नमः आत्मभावितायै नमः स्वाहायै नमः विश्वम्भरायै नमः सिद्ध्यै नमः साध्यायै नमः मेधायै नमः धृत्यै नमः कृत्यै नमः सुनीत्यै नमः संकृत्यै नमः नरवाहिन्यै नमः पूजाविभाविन्यै नमः सौम्यायै नमः भोग्यभाजै नमः भोगदायिन्यै नमः शोभावत्यै नमः शाङ्कर्यै नमः लोलायै नमः मालाविभूषितायै नमः परमेष्ठिप्रियायै नमः त्रिलोकसुन्दर्यै नमः नन्दायै नमः सन्ध्यायै नमः कामधात्र्यै नमः महादेव्यै नमः सात्विकायै नमः महामहिषदर्पघ्न्यै नमः पद्ममालायै नमः अघहारिण्यै नमः विचित्रमुकुटायै नमः रामायै नमः कामदात्र्यै नमः पीताम्बरधरायै नमः दिव्यविभूषणविभूषितायै नमः दिव्याख्यायै नमः सोमवदनायै नमः जगत्संसृष्ट्यवर्जितायै नमः निर्यन्त्रायै नमः यन्त्रवाहस्थायै नमः नन्दिन्यै नमः रुद्रकालिकायै नमः आदित्यवर्णायै नमः कौमार्यै नमः मयूरवरवाहिन्यै नमः पद्मासनगतायै नमः गौर्यै नमः महाकाल्यै नमः सुरार्चितायै नमः आदित्यै नमः नियतायै नमः रौद्र्यै नमः पद्मगर्भायै नमः निवाहनायै नमः विरूपाक्षायै नमः केशिवाहायै नमः महानिवासिन्यै नमः महाफलायै नमः अनवद्याङ्ग्यै नमः कामरूपायै नमः हरिद्वरायै नमः भास्वद्रूपायै नमः रात्र्यै नमः प्रणतक्लेशभञ्जनायै नमः कौशिक्यै नमः गोमिन्यै नमः रात्र्यै नमः त्रिदशालिविनाशिन्यै नमः बहुरूपायै नमः स्वरूपायै नमः विरूपायै नमः रूपवर्जितायै नमः भक्तार्तिशमनायै नमः भव्यायै नमः भवभावविनाशिन्यै नमः सर्वज्ञानपरीताङ्ग्यै नमः सर्वासुरविमर्दकायै नमः पिकस्पन्यै नमः सामगीतायै नमः भवाङ्कनिलयायै नमः प्रियायै नमः दीक्षायै नमः विद्याधर्यै नमः दीप्तायै नमः महेन्द्राहितपातिन्यै नमः सर्वदेवमयायै नमः कक्षायै नमः समुद्रान्तरवासिन्यै नमः कलङ्कायै नमः निराधारायै नमः नित्यसिद्धायै नमः निरामयायै नमः कामधेनवे नमः बृहद्गर्भायै नमः धीमत्यै नमः मौननाशिन्यै नमः निस्सङ्कल्पायै नमः निरातङ्कायै नमः विनयायै नमः विनयप्रदायै नमः ज्वालामालायै नमः सहस्राढ्यायै नमः देवदेव्यै नमः मनोमयायै नमः सुभगायै नमः सुविशुद्धायै नमः वसुदेवसमुद्भवायै नमः महेन्द्रोपेन्द्रभोगिन्यै नमः भक्तिगम्यायै नमः परावरायै नमः ज्ञानज्ञेयायै नमः परातीतायै नमः वेदान्तविषयायै नमः दक्षिणायै नमः दाहिकायै नमः दत्यायै नमः सर्वभूतहृदिस्थितायै नमः योगमायायै नमः विभागज्ञायै नमः महामोहायै नमः गणेयस्यै नमः सन्ध्यायै नमः सर्वसमुद्भूतायै नमः ब्रह्मवृक्षाश्रयायै नमः नित्यै नमः बीजाङ्कुरसमुद्भूतायै नमः महाशक्त्यै नमः महामत्यै नमः ख्यात्यै नमः प्रज्ञावत्यै नमः संज्ञायै नमः महाभोगीन्द्रशायिन्यै नमः ह्रीङ्कृत्यै नमः शङ्कर्यै नमः शान्त्यै नमः गन्धर्वगणसेवितायै नमः वैश्वानर्यै नमः महाशूलायै नमः देवसेनायै
नमः भवप्रियायै नमः महारात्र्यै नमः परानन्दायै नमः शच्यै नमः स्वप्ननाशिन्यै नमः वीर्यायै नमः जयायै नमः जगद्धात्र्यै नमः दुर्विज्ञेयायै नमः स्वरूपिण्यै नमः गुहाम्बिकायै नमः गणोत्पन्नायै नमः महापीठायै नमः मरुत्सुतायै नमः सत्यवाहायै नमः भवानन्दायै नमः जगज्योनये ॐ नमः जगन्मात्रे नमः जगन्मृत्यवे नमः जगदातीतायै नमः बुद्धिदायै नमः सिद्धिदात्र्यै नमः रत्नगर्भायै नमः रत्नगर्भाश्रयायै नमः परायै नमः दैत्यहन्त्र्यै नमः श्रेष्ठदात्र्यै नमः मङ्गलैकसुविग्रहायै नमः पुरुषान्तर्गतायै नमः समाधिस्थायै नमः तपस्विन्यै नमः निस्थितायै नमः त्रिनेत्रायै नमः सर्वेन्द्रियमनोधृत्यै नमः सर्वभूतहृदिस्थायै नमः संसारतारिण्यै नमः वेद्यायै नमः ब्रह्मणे नमः विवेद्यायै नमः महालीलायै नमः ब्राह्मण्यै नमः बृहद्यै नमः ब्राह्म्यै नमः ब्रह्मभूतायै नमः मधहारिण्यै नमः हिरण्मय्यै नमः महादात्र्यै नमः संसारपरिवर्तिकायै नमः सुमालिन्यै नमः स्वरूपायै नमः भास्विन्यै नमः धारिण्यै नमः उन्मूलिन्यै नमः सर्वसमाजै नमः सर्वप्रत्ययसाक्षिण्यै नमः सौम्यायै नमः चन्द्रवदनायै नमः ताण्डवासक्तमानसायै नमः सर्वशुद्धिकर्यै नमः शुद्धायै नमः मनत्रयविनाशिन्यै नमः जगत्त्रय्यै नमः जगन्मूर्त्यै नमः मूर्त्यै नमः अमृताश्रयायै नमः विमानस्थायै नमः विशोकायै नमः शोकनाशिन्यै नमः अनाहतायै नमः हेमकुण्डलिन्यै नमः काళ్यै नमः पद्मवासायै नमः सनातन्यै नमः सदाकीर्तये नमः सर्वभूतशयायै नमः देव्यै नमः सतां प्रियायै नमः ब्रह्ममूर्तिकलायै नमः कृत्तिकायै नमः पञ्चमालिन्यै नमः व्योमकेशायै नमः क्रियाशक्त्यै नमः इच्छाशक्त्यै नमः परायैकतये नमः क्षोभिकायै नमः खण्डिकाभेद्यायै नमः भेदाभेदविवर्जितायै नमः भिन्नायै नमः भिन्नसंस्थानायै नमः वशिन्यै नमः वंशधारिण्यै नमः मुख्यशक्त्यै नमः मुख्यतत्त्वायै नमः सर्वदायै नमः सर्वतोमुख्यै नमः भगिन्यै नमः निराधारायै नमः निराहारायै नमः निरङ्कुशपदोद्भूतायै नमः चक्रहस्तायै नमः शोधिकायै नमः सर्विण्यै नमः पद्मसम्भेदकारिण्यै नमः परावरविधानज्ञायै नमः महापुरुषपूर्वजायै नमः परावरज्ञायै नमः विद्यायै नमः विद्युज्जिह्वायै नमः जिताश्रयायै नमः विद्यामय्यै नमः सहस्राक्ष्यै नमः सहस्रवदनात्मजायै नमः सहस्ररश्म्यै नमः महेश्वरपदाश्रयायै नमः मालिन्यै नमः तन्मयायै नमः व्याप्तायै नमः चिन्मयायै नमः पद्मभेदिकायै नमः महाश्रयायै नमः महामन्त्रायै नमः महादेवमनोरमायै नमः व्योमलक्ष्म्यै नमः सिंहरथायै नमः चेकितानायै नमः अमितप्रभायै नमः विश्वेश्वर्यै नमः भगवत्यै नमः सकलायै नमः कालहारिण्यै नमः सर्ववेद्यायै नमः सर्वभद्रायै नमः रूप्यायै नमः गूढायै नमः गुहारण्यै नमः प्रलयायै नमः योगधात्र्यै नमः गङ्गायै नमः विश्वेश्वर्यै नमः कामदायै नमः कनकायै नमः कान्तायै नमः पञ्चगर्भप्रभायै नमः पुण्यदायै नमः कालकेशायै नमः भोक्त्र्यै नमः पुष्करण्यै नमः सुरेश्वर्यै नमः भूतिदात्र्यै नमः भूतिभूषायै नमः पञ्चब्रह्मसमुत्पन्नायै नमः परमार्थायै नमः अर्थविग्रहायै नमः वर्णोदयायै नमः भानुमूर्तये नमः वाग्विज्ञेयायै नमः मनोजवायै नमः मनोहरायै नमः महोरस्कायै नमः तामस्यै नमः वेदरूपिण्यै नमः वेदशक्त्यै नमः वेदमात्रे नमः वेदविद्याप्रकाशिन्यै नमः योगेश्वरेश्वर्यै नमः मायायै नमः महाशक्त्यै नमः महामय्यै नमः निष्कान्तस्थायै नमः दिगन्मूर्त्यै नमः भार्गव्यै नमः सुन्दर्यै नमः सुरभ्यै नमः नन्दिन्यै नमः विद्यायै नमः नन्दगोपतनोद्भवायै नमः भारत्यै नमः परमानन्दायै नमः परावरविभेदिकायै नमः सर्वप्रहरणोपेतायै नमः काम्यायै नमः कामेश्वरेश्वर्यै नमः अनन्तानन्दविभवायै नमः लेखायै नमः कनकप्रभायै नमः कूष्माण्डायै नमः रत्नाढ्यायै नमः सुगन्धायै नमः गन्धदायिन्यै नमः त्रिविक्रमपदोद्भूतायै नमः त्रिपुरास्यायै नमः शिवोदयायै नमः सुदुर्लभायै नमः धनाध्यक्षायै नमः धन्यायै नमः पिङ्गललोचनायै नमः शान्तायै नमः प्रभास्वरूपायै नमः पंकजायतलोचनायै नमः इन्द्राक्ष्यै नमः हृदयान्तस्थायै नमः शिवायै नमः मात्रे नमः सत्क्रियायै नमः गिरिजायै नमः सुगूढायै नमः नित्यपुष्टायै नमः निरन्तरायै नमः दुर्गायै नमः कात्यायन्यै नमः शरण्यै नमः चन्द्रिकायै नमः कान्तविग्रहायै नमः हिरण्यवर्णायै नमः जगत्यै नमः जगद्यन्त्रप्रवर्तिकायै नमः मन्दराद्रिनिवासायै नमः शारदायै नमः स्वर्णमालिन्यै नमः रत्नमालायै नमः रत्नगर्भायै नमः युष्ट्यै नमः विश्वप्रमाथिन्यै नमः पद्मानन्दायै नमः पद्मनिभायै नमः नित्यपुष्टायै नमः कृतोद्भवायै नमः नारायण्यै नमः दुष्टशिक्षायै नमः सूर्यमात्रे नमः
प्रियायै नमः ॐ महेन्द्रभगिन्यै नमः ॐ सत्यायै नमः ॐ सत्यभाषायै ॐ नमः सोमलायै नमः ॐ वामायै नमः ॐ पञ्चतपसां वरदात्र्यै नमः ॐ वाच्यवर्णेश्वर्यै नमः ॐ विद्यायै नमः ॐ दुर्जयायै नमः ॐ प्रतिक्रमायै नमः ॐ कालरात्र्यै ॐ नमः महावेगायै नमः ॐ वीरभद्रप्रियायै नमः ॐ भद्रकाल्यै नमः ॐ जगन्मात्रे नमः ॐ भद्राणां भद्रदायिन्यै नमः ॐ कराळायै नमः ॐ पिङ्गलाकारायै नमः ॐ कामभेत्र्यै ॐ नमः महावनसे नमः ॐ यशस्विन्यै ॐ नमः यशोदायै नमः ॐ षडध्वपरिवर्तिकायै नमः ॐ शङ्खिन्यै नमः ॐ पद्मिन्यै नमः ॐ सङ्ख्यायै नमः ॐ साङ्ख्ययोगप्रवर्तिकायै नमः ॐ चैत्राद्यै नमः ॐ वत्सरारूढायै नमः ॐ जगत्सम्पूर्णन्यै नमः ॐ इन्द्रजायै नमः ॐ शुम्भग्नियै नमः ॐ खेचराराध्यायै नमः ॐ कम्बुग्रीवायै नमः ॐ बलीडितायै नमः ॐ खगारूढायै नमः ॐ महेश्वर्यायै नमः ॐ सुपद्मनिलयायै नमः ॐ विरक्तायै नमः ॐ गरुडस्थायै नमः ॐ जगतीहृद्गुहाश्रयायै नमः ॐ शुम्भादिमथनायै नमः ॐ भक्तहृद्गह्वरनिवासिन्यै नमः ॐ जगत्त्रयारण्यै नमः ॐ सिद्धसङ्कल्पायै ॐ नमः कामदायै नमः ॐ सर्वविज्ञानदात्र्यै नमः ॐ अनल्पकल्मषहारण्यै नमः ॐ सकलोपनिषद्गम्यायै नमः ॐ दुष्टदुष्प्रेक्ष्य सत्तमायै नमः ॐ सद्वृतायै नमः ॐ लोकसंव्याप्तायै नमः ॐ तुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ क्रियावत्यै नमः ॐ विश्वामरेश्वर्यै नमः ॐ मुक्तिमुक्तिप्रदायिन्यै ॐ नमः शिवायै नमः ॐ धृतायै नमः ॐ लोहिताक्ष्यै नमः ॐ सर्पमालाविभूषणायै नमः ॐ निरानन्दायै नमः ॐ त्रिशूलासि धनुर्बाणादिधारिण्यै नमः ॐ अशेषध्येयमूर्त्यै नमः ॐ देवतानां देवतायै नमः ॐ नमः ॐ अम्बिकायै नमः ॐ गिरेः पुत्र्यै नमः ॐ विशुम्भविनिपातिन्यै नमः ॐ स्वर्णायै नमः ॐ स्वर्णरसितायै नमः ॐ अनन्तवर्णायै नमः ॐ सदाधृतायै नमः ॐ शाङ्कर्यै नमः ॐ शान्तहृदयायै नमः ॐ अहोरात्रविधायिकायै नमः ॐ पुष्पगोप्त्र्यै नमः ॐ गूढरूपायै नमः ॐ गुणपूर्णायै नमः ॐ गार्ग्यजायै नमः ॐ गौर्यै नमः ॐ शाकम्भर्यै नमः ॐ सत्यसन्धायै नमः ॐ सन्ध्यात्रये धृतायै नमः ॐ सर्वपापनिर्मुक्तायै नमः ॐ सर्वबन्धविवर्जितायै नमः ॐ साङ्ख्ययोगसमाख्यातायै नमः ॐ अप्रमेयायै नमः ॐ मुनीडितायै नमः ॐ शुद्धसुकुलोद्भूतायै नमः ॐ बिन्दुनादसमादृतायै नमः ॐ शम्भुवामाङ्गगायै नमः ॐ शशितुल्यनिभाननायै नमः ॐ वनमालाविराजन्त्यै नमः ॐ अनन्तशयनादृतायै नमः ॐ नरनारायणोद्भूतायै नमः ॐ नारसिंह्यै नमः ॐ दैत्यप्रमाथिन्यै नमः ॐ शङ्खचक्रपद्मगदाधरायै नमः ॐ सङ्कर्षणसमुत्पन्नायै नमः ॐ अम्बिकायै नमः ॐ सज्जनाश्रयायै ॐ नमः सुवृतायै नमः ॐ सुन्दर्यै नमः ॐ धर्मकामार्थदायिन्यै नमः ॐ मोक्षदायै नमः ॐ भक्तिनिलयायै नमः ॐ पुराणपुरुषादृतायै नमः ॐ महाविभूतिदायै ॐ नमः आराध्यायै नमः ॐ सरोजनिलयायै ॐ नमः समायै नमः ॐ अष्टादशभुजायै नमः ॐ अनार्यै नमः ॐ नीलोत्पलदलाक्षिण्यै नमः ॐ सर्वशक्तिसमारूढायै नमः ॐ धर्माधर्मविवर्जितायै नमः ॐ वैराग्यज्ञाननिरतायै नमः ॐ निरालोकायै ॐ नमः निरिन्द्रियायै नमः ॐ विचित्रगहनाधारायै ॐ नमः शाश्वतस्थानवासिन्यै नमः ॐ ज्ञानेश्वर्यै नमः ॐ पीतचेलायै नमः वेदवेदाङ्गपारगायै नमः ॐ मनस्विन्यै नमः मन्युमात्रे नमः ॐ महामन्युसमुद्भवायै नमः ॐ अमन्यवे नमः ॐ मुदास्वादायै नमः ॐ पुरन्दरपरिष्टुतायै नमः ॐ अशोच्यायै नमः ॐ भिन्नविषयायै नमः ॐ हिरण्यरजतप्रियायै नमः ॐ हिरण्यजनन्यै नमः ॐ भीमायै नमः ॐ हेमाभरणभूषितायै ॐ नमः विभ्राजमानायै नमः ॐ दुर्ज्ञेयायै नमः ॐ ज्योतिष्ठोमलप्रदायै नमः ॐ महानिद्रासमुत्पत्तये नमः ॐ निद्रायै नमः सत्यदेवतायै नमः ॐ दीर्घायै नमः ककुद्मिन्यै नमः ॐ पिङ्गजटाधारायै नमः ॐ मनोज्ञधिये नमः ॐ महाश्रयायै नमः ॐ नमोत्पन्नायै नमः ॐ तपःपारे प्रतिष्ठितायै नमः ॐ त्रितत्त्वमात्रे ॐ नमः सविधायै नमः ॐ सुसूक्ष्मायै नमः ॐ पद्मसंश्रयायै नमः ॐ शान्त्यतीतकलायै नमः ॐ अतीतविकारायै नमः ॐ श्वेतचेलिकायै नमः ॐ चित्रमायायै नमः ॐ शिवज्ञानस्वरूपायै नमः ॐ दैत्यमाथिन्यै नमः ॐ काश्यप्यै नमः ॐ कालसर्पाभवेणिकायै नमः ॐ शास्त्रयोनिकायै नमः ॐ क्रियेमूर्तये नमः ॐ क्रियामूर्त्यै नमः ॐ चतुर्वर्गायै नमः ॐ दर्शिन्यै नमः ॐ नारायण्यै नमः ॐ नरोत्पन्नायै नमः ॐ कौमुद्यै नमः ॐ कान्तिधारिण्यै नमः ॐ कौशिक्यै नमः ॐ ललितायै नमः ॐ नीलायै नमः ॐ परावरविभाविन्यै नमः ॐ हरेण्यायै नमः ॐ अद्भुतमाहात्म्यायै नमः ॐ वडवायै नमः ॐ वामलोचनायै नमः ॐ सुभद्रायै नमः ॐ चेतनाराध्यायै ॐ नमः शान्तिदायै नमः ॐ शान्तिवर्धिन्यै नमः ॐ दयादिशक्तिधनन्यै नमः ॐ शक्तिचक्रप्रवर्तिकायै ॐ नमः त्रिशक्तिधनन्यै नमः ॐ जन्यायै नमः ॐ षट्सूत्रपरिवर्णितायै नमः ॐ सुधौतकर्मणाराध्यायै नमः ॐ युगान्तधनात्मिकायै नमः ॐ सङ्कर्षण्यै नमः ॐ जगद्धात्र्यै नमः ॐ कामयोन्यै नमः ॐ किरीटिन्यै नमः ॐ ऐन्द्रियै नमः ॐ त्रैलोक्यनमितायै नमः ॐ वैष्णव्यै नमः ॐ परमेश्वर्यै
नमः प्रद्युम्नजनन्यै नमः बिम्बसमोष्ठ्यै नमः पद्मलोचनायै नमः मदोत्कटायै नमः हंसगत्यै नमः प्रचण्डायै नमः चण्डविक्रमायै नमः वृषाधीशायै नमः परात्मने नमः विन्ध्यपर्वतवासिन्यै नमः हिमवन्मेरुनिलयायै नमः कैलासपुरवासिन्यै नमः चाणूरहन्त्र्यै नमः नीतिज्ञायै नमः कामरूपायै नमः प्रवीतनवे नमः व्रतस्नातायै नमः धर्मशीलायै नमः सिंहासननिवासिन्यै नमः वीरभद्राधृतायै नमः वीरायै नमः महाकालसमुद्भवायै नमः विद्याधरार्चितायै नमः सिद्धसाध्याराधितपादुकायै नमः श्रद्धात्मिकायै नमः पावन्यै नमः मोहिन्यै नमः तदात्मिकायै नमः महाद्भुतायै नमः महाराक्ष्यै नमः सिंहवाहनगामिन्यै नमः मणिमनीषिण्यै नमः सुधावाण्यै नमः वीणावादनतत्परायै नमः श्वेतवाहनसेव्यायै नमः सन्मत्यै नमः अरुन्धत्यै नमः हिरण्याक्ष्यै नमः महानन्दप्रदायिन्यै नमः सुप्रभायै नमः सुमाल्याप्तकन्धरायै नमः पङ्कजाननायै नमः परावरायै नमः परारोहायै नमः सहस्रनयनार्चितायै नमः श्रीरूपायै नमः श्रीमत्यै नमः श्रेष्ठायै नमः शिवनाम्न्यै नमः शिवप्रियायै नमः श्रीप्रदायै नमः श्रुतकल्याणायै नमः श्रीधरार्धशरीर्यै नमः श्रीकलायै नमः तदृष्ट्यै नमः क्षुद्रायै नमः करातिसूदन्यै नमः रक्तबीजनिहन्त्र्यै नमः दैत्यसङ्घविमर्दिन्यै नमः सिंहारूढायै नमः सिंहिकास्यायै नमः दैत्यशोणितपायिन्यै नमः सुकीर्तिसहितायै नमः छिन्नसंशयायै नमः रसवेदिन्यै नमः गुणाभिरामायै नमः नागारिवाहनायै नमः निर्जरार्चितायै नमः नित्योदितायै नमः स्वयं ज्योतिषे नमः स्वर्णकायायै नमः वज्रदण्डाङ्कितायै नमः अमृतसञ्जीविन्यै नमः वज्रच्छन्नायै नमः देवदेव्यै नमः वज्रस्वविग्रहायै नमः माङ्गल्यायै नमः मङ्गलात्मने नमः मालिन्यै नमः माल्यधारिण्यै नमः गन्धर्व्यै नमः नमः चान्द्र्यै नमः खड्गायुधधरायै नमः सौदामिन्यै नमः प्रजानन्दायै नमः भृगोद्भवायै नमः ओमेयायै नमः अनङ्गायै नमः शास्त्रार्थकुशलायै नमः धर्मचारिण्यै नमः धर्मसर्वस्ववाहायै नमः धर्माधर्मविनिश्चयायै नमः धर्मशक्तये नमः धर्ममयायै नमः धार्मिकानां शिवप्रदायै नमः विधर्मायै नमः विश्वधर्मज्ञायै नमः धर्मार्थान्तरविग्रहायै नमः धर्मवर्ष्मायै नमः धर्मपूर्वायै नमः धर्मपारङ्गता ॐ धर्मपारङ्गतान्तरायै नमः धर्मोपदेष्ट्यै नमः धर्मात्मने नमः धर्मगम्यायै नमः धराधरायै नमः कपालिन्यै नमः शाकलिन्यै नमः कलाकलितविग्रहायै नमः सर्वशक्तिविमुक्तायै नमः कर्णिकारधरायै नमः अक्षरायै नमः कंसप्राणहरायै नमः धर्मधरायै नमः युगप्रवर्तिकायै नमः सन्ध्यायै नमः ध्येयविग्रहायै नमः स्वर्गापवर्गदात्र्यै नमः प्रत्यक्षदेवतायै नमः विद्यायै नमः विद्यगन्धायै नमः दिवाकरनिभप्रभायै नमः पद्मासनगतायै नमः खड्गबाणशरासनायै नमः शिष्टायै नमः विशिष्टायै नमः शिष्टेष्टायै नमः शिष्टश्रेष्ठप्रपूजितायै नमः शतरूपायै नमः शतावर्तायै नमः विततायै नमः रासमोदिन्यै नमः सूर्येन्दुनेत्रायै नमः प्रद्युम्नजनन्यै नमः सुष्ठुमायिन्यै नमः सूर्यान्तरस्थितायै नमः सत्प्रतिष्ठितविग्रहायै नमः विवृतायै नमः ज्ञानपारगायै नमः पर्वतात्मजायै नमः कात्यायन्यै नमः चण्डिकायै नमः चण्ड्यै नमः हेमवत्यै नमः दाक्षायण्यै नमः सत्यै नमः भवान्यै नमः सर्वमङ्गलायै नमः धूम्रलोचनहन्त्र्यै नमः चण्डमुण्डविनाशिन्यै नमः योगनिद्रायै नमः योगभद्रायै नमः समुद्रतनयायै नमः देवप्रियङ्कर्यै नमः शुद्धायै नमः भक्तभक्तिप्रवर्धिन्यै नमः त्रिनेत्रायै नमः चन्द्रमुकुटायै नमः प्रमथार्चितपादुकायै नमः अर्जुनाभीष्टदात्र्यै नमः पाण्डवप्रियकारिण्यै नमः कुमारलालनासक्तायै नमः ॐ हरबाहूपधानिकायै नमः विघ्नेशधनन्यै नमः भक्तविघ्नस्तोमप्रहारिण्यै नमः सुस्मितेन्दुमुख्यै नमः ॐ नम्यायै नमः जयाप्रियसख्यै नमः अनादिनिधनायै नमः प्रेष्ठायै नमः चित्रमाल्यानुलेपनायै नमः कोटिचन्द्रप्रतीकाशायै नमः कूटजालप्रमाधिन्यै नमः कृत्याप्रहारिण्यै नमः मारणोच्चाटन्यै नमः सुरासुरप्रबन्ध्याङ्घ्रयै नमः मोहघ्न्यै नमः ज्ञानदायिन्यै नमः षड्वैरिनिग्रहकर्यै नमः वैरिविद्राविण्यै नमः भूतसेव्यायै नमः भूतदात्र्यै नमः भूतपीडाविमर्दिकायै नमः नारदस्तुतचारित्रायै नमः वरदेशायै नमः वरप्रदायै नमः वामदेवस्तुतायै नमः कामदायै नमः सोमशेखरायै नमः दिक्पालसेवितायै नमः भव्यायै नमः भामिन्यै नमः भावदायन्यै नमः स्त्रीसौभाग्यप्रदात्र्यै नमः ॐ भोगदायै नमः रोगनाशिन्यै नमः ॐ व्योमगायै नमः भूमिगायै नमः ॐ मुनिपूज्यपदाम्बुजायै नमः
वनदुर्गायै नमः ॐ दुर्बोधायै नमः ॐ महादुर्गायै नमः ॐ श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै श्रीवनदुर्गापरादेव्यै नमो नमः सहस्रनामार्चनं समर्पयामि ॐ वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् वल्गरूषीरगन्धादिसुमनोहरम् धूपं गृहाण देवेशि दुर्गे देवी नमोऽस्तु ते भगवत्यै श्रीवनदुर्गायै नमो नमः दिव्यधूपमाघ्रापयामि दीपः सूत्रोल्लसद्वर्ति गोघृतेन समन्वितम् दीपं ज्ञानप्रदं देवि गृहाण परमेश्वरी ॐ श्रीवनदुर्गायै नमः साद्यन्त्रिवर्ति संयुक्तं वह्निनायोजितं प्रियं गृहाण मङ्गलं दीपं त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मान्नरयाद्घोरात् दिव्यज्योतिर्नमोऽस्तु ते ॐ श्रीवनदुर्गायै नमः साक्षात् प्रत्यक्षदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् जुषाणदेवि नैवेद्यं नानाभक्ष्यैः समन्वितं परमान्नं मया दत्तं सर्वाभीष्टं प्रयच्छ मे ॐ मोघमन्नं विन्दते अप्राचेताः सत्यं ब्रावीमि वद इत्सतस्य नार्यमणं पुष्याति नो सखा आयं केवलाघो भवति केवलादि कृशन्निद्भाल आशीतं कृणोति यन्नध्वा नमपावृन्ते चरित्रैः वदन् ब्रह्मा वादतो वनीयान् प्रणन्नापिरप्रणन्तमभिष्यात् एकापाद्भूयोद्विपदो विचक्रमे द्विपात्रिपादामभ्येति पश्चात् चतुष्पादेति द्विपदामभिस्परे सम्पश्यन् पङ्क्तिरूपतिष्ठामानः मध्ये मध्ये स्वादोदकं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि पुनराचमनीयं समर्पयामि ताम्बूलम् पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् ॐ श्रीवनदुर्गायै नमः पूगीफलताम्बूलं समर्पयामि ऋष्या स इन्द्रा भुङ्गीति मघावन्निन्द्रा भुङ्गीति भुङ्गिति प्राभुङ्गिति इन्द्रस्तसारपूता ॐ श्रीवनदुर्गायै नमः पूगीफलताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टा दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरिताति पर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनाम् सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात् तनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि साञ्चाग्ने तनुपं पिप्रयस्वास्मभ्यं च सौभगमायजस्व योभिर्जुष्टमयुजो निषिक्तन्तवेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इह मादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ओ अर्को देवा
గకార గణపతి సహస్రనామ పూర్ణాహుతి జరుగుతోంది. అందరూ దర్శనం చేసుకోండి. గకార గణపతి సహస్రనామದ పూర్ణాహుతి ಆಗ್ತಾ ಇದೆ. సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః అస్యామేవ ప్రతిష్ఠతి. పూర్ణాహుతి ముహూర్తస్సు ముహూర్తో అస్తు. శ్రీ గణేశాయ నమః. శ్రీ సరస్వత్యై నమః. శ్రీపాదవల్లభ నరసింహ సరస్వతి శ్రీ గురు దత్తాత్రేయాయ నమః. దత్తాత్రేయం మహాత్మానం వరదం భక్తవత్సలం ప్రపన్నార్తిహరం వందే స్మృతృగామీ సనోవతు. దీనబంధుం కృపాసింధుం సర్వకారణకారణం సర్వరక్షాకరం వందే స్మృతృగామీ సనోవతు. శరణాగత దీనార్త పరిత్రాణపరాయణం నారాయణం విభుం వందే స్మృతృగామీ సనోవతు. సర్వానర్థహరం దేవం సర్వమంగళమంగళం సర్వక్లేశహరం వందే స్మృతృగామీ సనోవతు. బ్రహ్మణ్యం ధర్మతత్వజ్ఞం భక్తకీర్తి వివర్ధనం భక్తాభీష్టప్రదం వందే స్మృతృగామీ సనోవతు. జై గురుదత్త. భక్తులందరూ కూర్చోవాలి, ఎవరు నుంచోకూడదు. తాపప్రశమనం వందే స్మృతృగామీ సనోవతు. సర్వరోగ ప్రశమనం సర్వపీడా నివారణం విపదుద్ధరణం వందే స్మృతృగామీ సనోవతు. జన్మ సంసార బంధఘ్నం స్వరూపానందదాయకం నిశ్రేయసపదం వందే స్మృతృగామీ సనోవతు. జయలాభ యశః కామదాతుర్దత్తస్య యస్తవం భోగమోక్షప్రదస్యేమం ప్రపఠేత్ సకృతి భవేత్. శ్రీ గణేశాయ నమః. శ్రీ సరస్వత్యై నమః. శ్రీపాదవల్లభ నరసింహ సరస్వతి శ్రీ గురు దత్తాత్రేయాయ నమః. కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలినీ దేశోऽयं క్షోభరహితः సజ్జనాः సంతు నిర్భయాः. అపుత్రాः పుత్రిణः సంతు పుత్రిణः సంతు పౌత్రిణः అధనాः సధనాः సంతు జీవంతు శరదాం శతం. సర్వే చ సుఖినः సంతు సర్వే సంతు నిరామయాः. సర్వే భద్రాణి పశ్యంతు మా కశ్చిద్ దుఃఖభాగ్ భవేత్. ఓం అనృణా అస్మిన్నృణాః పరస్మిగ్స్తృతీయే లోకే అనృణా స్యామా. ఏ దేవయానా ఉత పితృయానాः సర్వాన్ పథో అనృణా ఆక్షీయేమ. ఓం సహనా భవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. Good evening, ladies and gentlemen. My name is Rishinath, and I'm the official adjudicator for Guinness World Records, headquartered in London. I came here today. Arrived in Mysore yesterday, but I came today, and my task was to adjudicate the record attempt for the largest display of bonsai trees. From the beginning, what I experienced was a sense of calm and serene when I was amidst the bonsai trees which were displayed here. It was a very difficult record to achieve. The earlier record was 3,333 trees, and it was achieved in Pune, India on 15th November 2018, quite a few years back. It gave me immense pleasure as we went through the auditing process. Now, Guinness World Records sets down very strict guidelines for any record achievement, and this was no exception. I have been working with Guinness for the past 9 years and have seen various records on various themes, and each one has been unique, and this is no exception. However, how does this differ from other records? First of all is the spiritual and the reverence which is there for nature in this record. It gives me immense pleasure now to declare that after a careful and stringent audit, it was found that there are 10,836 bonsai trees on display here today, thereby setting a new Guinness World Record title. And no one more deserving
And with great admiration, reverence, and respect, I would like to congratulate His Holiness Dr. Sri Ganapati Sachidananda Swamiji on having achieved this wonderful Guinness World Record. We at Guinness World Records have, when someone achieves a record, we have a tagline which we say, Swamiji, you are now officially amazing. Thank you. And I will now like to present the certificate. Today's bonsai Guinness record is not only my effort. This effort is so many people and background. They are like a bone. They are like a working for day and night. So I am given only drawing and instructions what a tree wants to which place. Bombay, Calcutta and areas, Madras, Hyderabad. I have given only hints. What are you looking for this in the dayas? The 27 nakshatras is a very rare bonsai. Normally, we have seen only 3-4 kinds of only bonsai. The ficus family and little 2-3 different trees we have seen. But in my opinion, we want to put all trees to bonsai. We need, in the future generation. If you say Ashwatha Vriksha, they don't know what it is, Ashwatha Vriksha. So we have seen only television or photography. Or if you go to only village, then we want to see that Vriksha. Because in city people and city convent students, they don't know about banyan tree, Ashwatha Vriksha, or some other Datta Vriksha, they don't know. Because so nowadays the science is going for very fast. Killing science. One side is very happy, but one side is slow poison, killing science. New weapons, nuclear weapons. So we need for trees. Lot of trees we need. Such an environment
And also time to time we want to rains, time to time for good oxygen. No good oxygen, no more. If you go to America and bigger city, they're selling oxygen boxes. Some beaches we want to purchase an oxygen box to put in our pocket. Such a pity. It's not good. So why not we will in Treta Yuga, in this Rama Yuga, there was a Kishkinda Mulika bonsai, Datimukha. He found out the first bonsai trees in Hampi. There are so many hill stations, Sayadri hill stations. And he grow so many different fruits trees and different puja trees and medicinal trees. But he didn't want to show anyone. That is a hidden garden, Kishkinda. One day Sugriva also asked, I want to see your garden, because he is uncle. Dadimukha is uncle. No. He said, no. I'm not giving any permission to see in our garden. That is the first bonsai garden. Then after Ramayana, I think you know the story of Ramayana. Sri Hanuman find the Sita, and the very happy occasion. Rama also very happy occasion. And Sugriva also very happy. And then suddenly Sugriva says, you go and see the Kishkinda Mulika, Kishkinda Vana, go and take freedom. All monkeys went the Kishkinda bonsai garden, finished. Kacha, pacha, kacha, kacha, pacha, pacha, kacha, pach, finished. Happy. Unseasoned fruits, unseasoned flowers, different fruits. Very, very small trees. Because monkey also very short. And they don't know, the vana is in this hill, in the middle of two hills, they don't know people, the hidden. అన్నీ నాశనం చేసి పెట్టేశారు. तो सब खराब हो गया. सीता के ढूंढने के बाद श्री राम बहुत खुशी हो गया, सुग्रीव भी बहुत आनंद हो गया. इसी समय ऑर्डर दिया है मैं किष्किंधा मूलिका वन में चलो, लेकिन दधिमुख को मालूम नहीं था. He didn't know about this order. And he cried and he cried, he jumped, he upset. ఇంత పని చేశారు మీరు, నిజంగా కోతులే మీరు అన్నాడు. తాను కోతునే. He also monkey. He said, so all the monkeys, you are all monkeys. He also monkey, big monkey, you know. మీరంతా కోతులు, ನೀವೆಲ್ಲ ಕೋತಿಗಳು, நீங்கெல்லாம் கோத்திகள் தான். இப்படி எல்லாம் பண்ணிட்டு நம்ம செடிகள் எல்லாம் என்ன ஆயிடுச்சு, இப்படி பண்ணிட்டு உலகத்துக்கு எப்படி தெரியணும் போன்சாய். Influence of the same family Thailand, influence of same family Nepal, influence of same family in Japan. Now Thailand, Malaysia, that all places in Japan, మీరు అక్కడ వెళ్ళి చూడండి, బోన్సాయ్ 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 బోన్సాయ్. ద ఫస్ట్ త్రేతా యుగ మే
हमारा लिए हमारा भारत भूमि में फर्स्ट बोनसाई आवर लीडर दधिमुखा